विश्वासः। कनकनामकस्य कुसीदवणिजः कार्यालये शशाङ्कः नाम युवकः कार्यं करोति स्म। कार्यस्य अनुगुणं वेतनं न लभ्यते इति कारणेन सः तम् उद्योगं परित्यज्य नागभूषणनामकस्य अपरस्य धनिकस्य समीपं गत्वा उद्योगं प्रार्थितवान्। नागभूषणः शशाङ्कस्य वचनानि श्रुत्वा भवतु चिन्तयामः इति उक्त्वा अन्तः गत्वा 10 रूप्यकाणाम् एकं बन्धम् आनीय शशाङ्काय दत्त्वा भोः अत्र 1,000 रूप्यकाणि सन्ति एतानि कनकवर्याय दत्त्वा आगच्छतु इति उक्तवान्। अस्तु इति उक्त्वा शशाङ्कः तद्धनं नीत्वा अर्धघण्टायाः अनन्तरं प्रत्यागतवान्। तदा नागभूषणः तं 1,000 रूप्यकाणि सम्यक् प्रापितवान् खलु इति पृष्टवान्। आम् इति उक्तवान् शशाङ्कः। तदा नागभूषणः कोपेन अहं 10 रूप्यकाणि अधिकतया दत्तवान् आसम्। तानि 10 रूप्यकाणि भवान् अपहृतवान् अस्ति। भवादृशाय चोराय उद्योगः नास्ति अत्र इति उक्तवान्। स्वामिन्, भवान् 1,000 रूप्यकाणि सन्ति इति उक्त्वा एव मम हस्ते धनं दत्तवान् आसीत्। यदि भवतः पुरतः एव धनस्य गणनाम् आकरिष्यम् तर्हि भवती मम विश्वासः नास्ति इति भवति इति चिन्तयित्वा अहं तथैव गतवान्। परं कनकवर्याय दानसमये गणयित्वा दत्तवान्। तद्धनं भवते प्रत्यर्पणीयम् इत्येव अहं चिन्तितवान् आसम्। परं तदर्थम् अवकाशम् अदत्त्वा भवान् मां चोरं भावितवान् अस्ति। सेवकः स्वामिनि विश्वासवान् स्यात् इति यथा भवान् भावयति तथैव स्वामी सेवके विश्वासवान् स्यात् इति अहं भावयामि। अतः मम अत्र कार्यस्य आवश्यकता नास्ति। मया कृतस्य कार्यस्य निमित्तम् एतानि 10 रूप्यकाणि वेतनम् इति भावयामि इति उक्त्वा ततः निर्गतवान् शशाङ्कः।